Hare Krishna everyone. We are learning Ramaraksha Stotram. We have learned from the main verses, 7 verses. Today we will commence the 8th verse. So all of you repeat after me. Sugriveshaha सुग्रीवेशः Kati Kati Patu पातु Shakti Saktini शक्तिनी Hanumat Hanumat Prabhuhu प्रभुः Uru ऊरु Raghutamaha रघुतमः Patu पातु Rakshaha रक्षः Kula कुल Vinashakrit Sugriveshakati Patu सुग्रीवेशकटी पातु Sakthini Hanumat Prabhuhu शक्तिनि हनुमत् प्रभुः Uru Raghuttama Patu ऊरु रघुतम पातु पातु Raksha Kula Vinashakrit रक्षकुल विनाशकृत् विनाशकृत् Sugriveshakati Patu Sakthini Hanumat Prabhuhu सुग्रीवेशकटी पातु शक्तिनी हनुमत् शक्तिनि प्रभुः हनुमत् प्रभुः Uru Raghuttama Patu Raksha Kula Vinashakrit ऊरु रघुतम पातु रक्षकुल विनाशकृत् रक्षकुल विनाशकृत् Sugriveshakati Patu Saktini Hanumat Prabhuhu Uru Raghuttama Patu Raksha Kula Vinashakrit सुग्रीवेशकटी पातु शक्तिनी हनुमत् प्रभुः ऊरु रघुत्तमः पातु रक्षकुल विनाशकृत् विनाशकृत् Let Rama, master of Sugriva, protect my waist. Let Rama, lord of Hanuman, protect my hips. Let Rama, the best of the Raghu dynasty, and who is the destroyer of the Rakshasas, protect my thighs. Sugrivesha Kati Patu सुग्रीवेशकटी पातु Sugrivesha Kati Patu सुग्रीवेशकटी पातु Sakthini Hanumat Prabhuhu शक्तिनि हनुमत् प्रभुः Sakthini Hanumat Prabhuhu शक्तिनि हनुमत् प्रभुः Uru Raghuttama Patu ऊरु रघुत्तमः Uru Raghuttama Patu Raksha Kula Vinashakrit Raksha Kula Vinashakrit Sugrivesha Kati Patu Saktini Hanumat Prabhuhu सुग्रीवेशकटी पातु शक्तिनि हनुमत् प्रभुः Sugrivesha Kati Patu Saktini Hanumat Prabhuhu सुग्रीवेशकटी पातु शक्तिनी हनुमत् हनुमत् प्रभुः Uru Raghuttama Patu Raksha Kula Kula Vinasha रक्षक कुलविनाशकृत्। ऊरु रघुत्तम पातु रक्षक कुलविनाशकृत्। सुग्रीवेश कटी पातु शक्तिनी हनुमत् प्रभुः। ऊरु रघुत्तम पातु रक्षक कुलविनाशकृत्। सुग्रीवेश हनुमत् प्रभुः। सुग्रीवेश कटी पातु शक्तिनी हनुमत् प्रभुः। ऊरु रघुत्तम पातु रक्षक कुल विनाशकृत्। सुग्रीवेश कटी पातु हनुमत् प्रभुः। रघुत्तम पातु कुलविनाशकृत्। Verse number 9. Januni Januni Setukrut Setukrut Patu Patu Janghe Janghe Dashamukhantakah Dashamukhantakah Padau Padau Vibhishana Vibhishana Shrida Patu Patu Ramokhilam Ramokhilam Vapuhu. Vapuhu. Third part में we don't pronounce as Shridaha because we are not technically giving a pause there. Januni Setukrut Patu Janghe Dashamukhantakah. Januni Setukrut Patu Janghe Dashamukhantakah Padau Vibhishana Shrida Patu Ramokhilam Vapuhu. Padau Vibhishana Shrida Ramokhilam Vapuhu. Januni Setukrut Patu Janghe Dashamukhantakah Padau Vibhishana Shrida Patu Ramokhilam Vapuhu. Januni Setukrut Patu Janghe Dashamukhantakah Vibhishana Shrida Patu Ramokhilam Vapuhu. Let Rama, the one who built Rama Setu bridge, protect my knees. Let Rama, the killer of the 10-faced Ravana, protect my shins. Let the one who gave blessings to Vibhishana protect my feet. Let Rama protect my entire body. Yeah. Januni Setu Krit Patu. Januni Setukrut Patu Januni Setukrut Patu. Januni Setukrut Patu Janghe Dashamukhantakah. Janghe Dashamukhantakah. Janghe Dashamukhantakah. Dashamukhantakah. Padau Vibhishana Shrida. Padau Vibhishana Shrida. Padau Vibhishana Shrida. Padau Vibhishana Shrida. Patu Ramokhilam Vapuhu. Patu Ramokhilam Vapuhu. Patu Ramokhilam Vapuhu. Patu Ramokhilam Vapuhu. जानुनी सेतुकृत् पातु जङ्घे दशमुखान्तकः। अनुसेतुकृत्पातो जङ्घे दशमुखान्तः। जानुनी सेतुकृत् पातु जङ्घे दशमुखान्तकः। जानुनी सेतुकृत्पातो जङ्घे दशमुखान्तकः। पादौ विभीषण श्रीधर पातु रामोऽखिलं वपुः। पादौ विभीषण श्रीधा पातो रामोऽखिलं पादौ विभीषण श्रीधर पातु रामोऽखिलं वपुः। पादौ विभीषण श्रीत पातो रामोऽखिलं वपुः। जानुनी सेतुकृत् पातु जङ्घे दशमुखान्तकः। पादौ विभीषण श्रीधर पातु रामोऽखिलं वपुः। जानुनी सेतुकृत् पातो जङ्घे दशमुखान्तकः। पादौ विभीषण श्रीत पातु रामोऽखिलं वपुः। रामोऽखिलं वपुः। जानुनी सेतुकृत् पातु जङ्घे दशमुखान्तकः। पादौ विभीषण श्रीधर पातु रामोऽखिलं वपुः। जानुनी सेतुकृत् पातो जङ्घे दशमुखान्तकः। विभीषण श्रीत पातु रामोऽखिलं वपुः। Verse number 10. एतां रामबलोपेतां रामबलोपेतां रक्षां रक्षां यः यः सुकृती सुकृति पठेत् पठेत् स चिरायुः चिरायुः सुखी सुखी पुत्री पुत्री विजयी विजयी विनयी विनयी भवेत्। भवेत्। एतां रामबलोपेतां एतां रामबलोपेतां रक्षां य सुकृति पठेत् रक्षां यः सुकृति पठेत् स चिरायु सुखी पुत्री चिरायु सुखी पुत्री विजयी विनयी भवेत्। विजयी विनयी भवेत्। एतां रामबलोपेतां रक्षां य सुकृति पठेत् एतां रामबलोपेतां पठेत् स चिरायु सुखी पुत्री विजयी विनयी भवेत्। चिरायु सुखी विजयी विनयी भवेत्। एतां रामबलोपेतां रक्षां यः सुकृति पठेत् स चिरायु सुखी पुत्री विजयी विनयी भवेत्। एतां रामबलोपेतां रक्षां यः सुकृति पठेत् स चिरायु सुखी विजयी विनयी भवेत्। Only the fortunate can read this protective prayer powered by Rama. Those who read this prayer will live long, be blessed with sons and victorious, and will be very obedient. Etam Rama Balopetam. एतां रामबलोपेतां एतां रामबलोपेतां रक्षां यः सुकृती पठेत्। रक्षां यः सुकृती पठेत्। रक्षां यः सुकृती पठेत्। रक्षां यः सुकृती पठेत्। सचिरायु सुखी पुत्री। सचिराय सुखी पुत्री। सचिरायु सुखी पुत्री। सचिराय सुखी पुत्री। विजयी विनयी भवेत्। विजयी भवेत्। भवेत्। विजयी विनयी भवेत्। विजयी विनयी भवेत्। एतां रामबलोपेतां रक्षां यः सुकृती पठेत्। एतां बलोपेतां यः सुकृती पठेत्। एतां रामबलोपेतां रक्षां यः सुकृती पठेत्। एतां रामबलोपेतां रक्षां यः सुकृती पठेत्। सचिरायु सुखी पुत्री विजयी विनयी भवेत्। सचिरायु सुखी पुत्री विजय विनय भवेत्। सचिरायु सुखी पुत्री विजयी विनयी भवेत्। सचिरायु सुखी पुत्री विजयी विनयी भवेत्। एतां रामबलोपेतां रक्षां यः सुकृती पठेत्। सचिरायु सुखी पुत्री विजयी विनयी भवेत्। एतां रामबलोपेतां रक्षां यः सुकृती पठेत्। सचिरायु सुखी पुत्री विजयी विनयी भवेत्। एतां रामबलोपेतां रक्षां यः सुकृती पठेत्। सचिरायु सुखी पुत्री विजयी विनयी भवेत्। एतां रामबलोपेतां रक्षां यः सुकृती पठेत्। सचिरायु सुखी पुत्री विजयी विनयी भवेत्। Verse number 11. Patala Bhutala Vyoma Charina Chadma Charinaha Na Drashtum Api Shaktaste Rakshitam Rama Namabhihi Rama Namabhihi Patala Bhutala Vyoma Charinash Chadma Charinash Chadma Charinaha The second one is not Chadma, it is Chadma. Okay. Charinash Chadma Charinaha. Na drashtum api shaktaste Rakshitam Rama Namabhihi Patala Bhutala Vyoma Charinash Chadma Charinaha. न द्रष्टुम् अपि शक्तास्ते रक्षितं राम नामभिः। दृष्टमपि रक्षितं राम नामभिः। पातालभूतलव्योमचारिणश्छद्मचारिणः न द्रष्टुम् अपि शक्तास्ते रक्षितं राम नामभिः। रक्षितं राम नामभिः। Ramanamam protects from invisible forces who wander secretly around the three worlds, underworld, earth and heaven. Patalabhyutala bhutala vyoma, पातालभूतलव्योम Patalabhutala vyoma, पातालभूतलव्योम Charinashchadmacharinah, Charinashchadmacharinah, न द्रष्टुमपि शक्तास्ते, न द्रष्टुमपि शक्तास्ते, रक्षितं रामनामभिः। रक्षितं रामनामभिः। पातालभूतलव्योमचारिणश्छद्मचारिणः, पातालभूतलव्योमचारिणश्छद्मचारिणः, न द्रष्टुमपि शक्तास्ते रक्षितं रामनामभिः। न द्रष्टुमपि शक्तास्ते रक्षितं रामनामभिः। पातालभूतलव्योमचारिणश्छद्मचारिणः न द्रष्टुमपि शक्तास्ते रक्षितं रामनामभिः। पातालभूतलव्योमचारिणश्छद्मचारिणः न द्रष्टुमपि शक्तास्ते रक्षितं रामनामभिः। Whatever shlokas we learned today, उसका revision होगा by me, verse number 8 to 11. All of you simply listen. Sugrivesh katipato shaktini Hanumat prabhuh ऊरु रघुत्तम पातु रक्षक कुल विनाशकृत् जानुनी सेतु कृत् पातु जंघे दशमुखान्तकः पादौ विभीषण श्रीद पातु रामोऽखिलं वपुः। एतां रामबलोपेतं रक्षां यः सुकृति पठेत् सचिरायु सुखी पुत्री विजयी विनयी भवेत्। पाताल भूतल व्योम चारिणश्छद्मचारिणः न द्रष्टुमपि शक्तास्ते रक्षितं राम नामभिः। Repeat after me. Hare Krishna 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 Hare Hare. Hare Krishna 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 Hare Hare. Hare Rama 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 Hare Hare. Hare Rama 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 Hare Hare.